अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागाना च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मना सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागाना च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मना सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनंतं वासुकीशेषं पद्मनाभं च कमलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नमामि नागाना च महात्मना सायंकाले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्।
अनन्तं वासुकीशेषं पद्मनाभं कचकम्बलं शङ्खपालं दत्तराष्ट्रं तक्षिकं कालियं तथा इदानीं नमामि नागानं च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकीशेषं पद्मनाभं च कम्बलं साङ्ख्यपालं दत्तराष्ट्रं तक्षिकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकीशेषं पद्मनाभं च कम्बलं साङ्ख्यपालं दत्तराष्ट्रं तक्षिकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकीशेषं पद्मनाभं च कम्बलं साङ्ख्यपालं दत्तराष्ट्रं तक्षिकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकीशेषपद्मनाभं सूक्ष्मकम्बलं शङ्खपालं दत्तराष्ट्रं तक्षिकं कालियं तथा एतानि नमामि नागानं च महात्मनं सायङ्काले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकीशेषं पद्मनाभं च कम्बलं साङ्ख्यपालं दत्तराष्ट्रं तक्षिकं कालियं तथा एतानि नमामि नागानं च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषिता तस्य विस्मयं नास्ति सर्वत्र विजयी भवेत्।